अथ विंशोऽध्यायः। सायं देवभक्तिवर्णनम्। नामधारक उवाच। को मत्पूर्वः कथं तेन सेवितो भगवान् प्रभुः, यत्प्रभावान् ममेदृग्धिस्तच्छ्रोतुं सादरोऽस्म्यहम्। सिद्ध उवाच। प्रागुक्तं यवनात् त्रातः सायं देव इति प्रिय, पूर्वः स एव ते श्रौषीद्गुरुं गन्धर्वपुस्थितं। तत्रैत्यप्रणतो विप्रो मठे दृष्ट्वा परात्परं, नत्वा दण्डवदस्तौषीदुपसङ्गृह्य पद्वयं। परमात्मन् परञ्ज्योतिः श्रीनृसिंहसरस्वती, भक्तेशश्रुतिचिन्त्यं ते सर्वतीर्थाश्रयं पदं। नमर्त्यस्त्वं महेशोऽसि त्रय्यात्मा मानवाकृतिः, प्राणदानक्षमां वाढ्यकमण्डलुकरोऽसि कः। दुष्टनिग्रहसद्रक्षाक्षमदण्डकरोऽस्यजः, शिवोऽसि मुक्तिदः पापतापनाशक्षमोऽग्रदृक्। मृतो जीवितो येन दुग्धालुलायि, वशाशुष्ककाष्ठं तरुत्वं प्रणीतं। क्षणादन्त्यजोऽप्युद्धृतस्तेऽनुभावं, क्षितौ कोऽर्हति ज्ञातुमन्यत्तवापि। श्रीगुरुरुवाच। स्तुत्या न यास्मि ते विप्रभृशं तोषमुपागतः, भूयात्ते वंशमात्रस्य श्रद्धा भक्तिर्मयि ध्रुवा। कच्चित् क्षेमं युवत्यादेस्तव ब्रूहि क्व तिष्ठसि, कालेन बहुना विप्रसङ्गतोऽस्यद्य मत्प्रिय। सायं देव उवाच। देवदेव जगन्नाथ भगवन् त्वत्प्रसादतः, सर्वेषां क्षेममस्तीश काञ्च्यां तिष्ठाम्यहं स्वकैः। योगक्षेमेक्षका भ्रातृपुत्रा मे तेऽनुकम्पय, त्वत्पादाब्जरसं पातुमलिप्रायोऽस्मि सम्प्रति। श्रीगुरुरुवाच। कष्टं मे सेवनं नाज्ञकोऽपि ज्ञातुं न शक्यते, ग्रामे नदीतटेरण्ये दुर्गमेऽपि वसाम्यहं। तच्छ्रुत्वा सोऽनुयास्यामि यत्र क्वापीत्थमाददे, तथेत्युक्त्वैकदा शम्भुस्तेनागात्सह सङ्गमम्। निवार्यान्यान् समं तेन स्थित्वा श्वत्थतले निशि, वृष्ट्यैतदादिदेशाब्दमकालेऽपि परीक्षितुं। गर्जिताब्दो ववर्षारं झञ्झावातसखस्तदा, क्षणप्रभापि मुष्णन्ति दृष्टिमासीदनुक्षणम्। उपर्युपरि वस्त्रैस्तं समन्तात् सप्रकम्पितं, सहिष्णुः श्रीगुरुं भेज आसारार्तिरणद्विजः। यामाभ्यां खण्डितं वर्षं दृष्ट्वोचेतं गुरुः पुरं, गत्वाग्निमानयात्यन्तं क्लिन्नाङ्गे शीतमुत्थितं। कुत्रापीतस्ततो पश्यन् याहि मामनुचिन्तयन्, तच्छ्रुत्वा गात्सकरकचूर्णिताङ्गोऽपि शीकरैः। क्लेदितात्माप्यनुध्यायन् चञ्चला तेजसोऽयनं, प्रविश्य गोपुराद्वास्थदत्तमार्गः पुरं स तु। गृहीतभाजनन्यस्तवह्निः शीघ्रं न्यवर्तत, ज्ञातुं गुरूक्तिहेतुं सव्यधाद्दृष्टिमितस्ततः। पार्श्वद्वयतलस्थोऽग्रसर्पौ दृष्ट्वागमज्जवात्
दृष्ट्वानुयातावपि तौ भीतो दध्यौ हरेः पदम् तदोच्चैः सङ्गमे वेदध्वनिं श्रुत्वा विलोक्य च द्योतं भ्रान्तो द्रुतं प्राप्य दृष्ट्वैकं स्वगतं द्विजः कैः कृतोऽयं ध्वनिर्द्योतः क्वेत्यभूच्छङ्कितः सतं भीतं प्राह गुरुर्माभिस्त्वद्गुप्त्यैतौ प्रचोदितौ तदाप्यहि गुरुं नत्वा जग्मतुस्तं प्रभुर्द्विजं प्राहेदृशी गुरोः सेवा मरुतामपि दुष्करा। सायन्देव उवाच भगवन्ननुकम्पाब्धे शरणागतवत्सल सेवा तत्त्वमुपाख्याहि श्रीगुरोस्तारकं परम्। श्रीगुरुरुवाच छायौपम्येन संसेव्यो गुरुस्तत्त्वमिदं परं प्रार्पयेन्नियतं देहं सार्थं तस्मै परार्थदृक् सर्वभावेन बुद्ध्वेषं तं भजेत् तत्प्रसादभुक् तद्ध्यानजीवनस्तत्पत्तीर्थपस्तत्कथारतिः दुस्साध्येऽपि यदादिष्टः कार्ये भक्त्या तदारभेत् आरब्धं स नयेत् सिद्धिं भीतः कालोऽप्यपैत्यतः शृणु गौरीश संवादं ब्राह्मस्त्वष्टा भजद्गुरुं विद्यार्थी सर्वभावात्तद्दार्ढ्यं ज्ञातुं गुरुर्जगौ वर्षास्वापः पतन्त्यत्र प्रत्यब्दमुटजेत्वतः रचयैकं गृहं रम्यं सुखदं नूत्नवत्सदा। शिष्यं तदाश्रित्य यान्तं गुरुस्त्रीः प्राह कञ्चुकं देहि मेऽङ्गमितं चित्रं मनोहरमकृत्रिमं पुत्रोऽप्याहाङ्घ्रियोग्ये मे पादुके देहि येऽम्भसि गर्तेऽपि यातुः सुखदे चिन्तितस्थलनायके कन्याः कुण्डले दन्तिदन्तभूतं प्रदेहि मे लसत्क्रीडागृहं चैकस्तम्भं पुत्तलिका अपि सचेतनाः सदा येषु पाकः शैत्यं न यास्यति अनञ्जनस्पृग्भाण्डानीत्याकर्ण्यसययौवनम् अज्ञोऽस्म्यप्यत्र गुर्वर्थं मर्तव्यमिति तं वने निर्विण्णमाययौ कश्चिदवधूतो दयार्द्रधीः व्यपेतभिः प्रहृष्टात्मा गुरुभावनया सतम् उपसङ्गृह्य तत्तस्मै शशंस गुरुभाषितम् तमाश्वास्याब्रवीत् साधुः काशीक्षेत्रे त्वभीष्टदे सति जाग्रति विश्वेशे किं केषां दुर्लभं वद तत्रत्यपुण्यं को वेत्ति तद्वास्युद्वीक्षणादपि अपैत्यघौघः किं वाच्यं सुखमानन्दकानने पुमर्थदोऽपि विश्वेशः प्राणिमात्रं मृतं क्षणात् सतारकोपदेशेन दत्ते मुक्तिमनुक्षणम्। शिष्य उवाच क्वास्ते काशी क्व विश्वेशो जाने स्वर्भुवि वा न तत् प्रार्थये तारकं त्वां मे दर्शयाज्ञोऽस्मि केवलम्। सप्राह त्वां नयाम्यद्य त्वद्योगात् क्षेत्रदर्शनं स्यान्मेऽप्ययत्नतो जन्म साफल्यं यद्यदीक्षणात् तमादाय ततो योगगत्या शीघ्रं महामुनिः काशीं गत्वा क्षेत्रयात्रां यथाक्रममुपादिशत्
विश्वेशदर्शनं चान्तर्गृहयात्रां यथाक्रमं दक्षिणोदङ्मानसाख्यां पञ्चक्रोशीं च विस्तरात् स्नानदानार्चनश्राद्धयुक्तां यात्रां च पाक्षिकीं भवानीशो हरिर्धुण्डिर्दण्डपाणिश्च भैरवः गुहः काशी च गङ्गाद्या देवालिङ्गानि सर्वशः इत्यादीनां पूजनं च निवेद्य स्थापनं तथा स्वनामाङ्कितलिङ्गस्य कथयित्वा यथोक्तवत् कुरु प्रसीदेद्विश्वेश इत्युक्त्वान्तर्दधे स्वयं मद्भावस्य परीक्षायै गुरुरूपान्तरादयं प्राप्तः किलेति मत्वा स यथा निर्दिष्टमाचरत् चरित्वा क्षेत्रयात्रां स लिङ्गं संस्थापयत् तदा विश्वेशो दर्शयित्वा स्वं रूपं प्रीतोऽब्रवीदिदम् वत्स वत्स पवित्रोऽसि गुरुभक्त्या विशुद्धया धन्योऽस्यनुगृहीतोऽसि वृणीष्वाभीप्सितं वरं शिष्योऽपि गुरुतत्पत्नी पुत्रोक्तिस्तं तदाब्रवीत् कलाविद्यापटुर्भूत्वा ज्ञानविज्ञानवानिह प्रसार्य क्वापि चातुर्यं लोकख्यातो भविष्यसि इत्युक्त्वान्तर्दधे विश्वेट् ततः सोऽप्याययौ गुरुं याचिताखिलवस्तूनि श्रीविश्वेशप्रसादतः निर्मायादात्कृती तेन गुरुस्तुष्टस्तमब्रवीत् भूत्वा ज्योतिंषि यावत्त्वं चिरजीवी प्रसार्य सत् चातुर्यं सर्वलोकेषु त्वं स्रष्टेवापरो भव तव सर्वर्धिनिधयो वशाश्चिन्ताव्यथादिकाः न स्पृशन्ति कदापि त्वां प्रसादोऽयं मम ध्रुवः ततः प्रस्थापयामास तं स्वस्थानमुपेत्य सः भूत्वा गुरूक्तवध्यास्ते श्रीमांस्त्वष्टाखिलश्रुतः इति गौर्यै शिवेनोक्तं सेवातत्त्वं त्विदं गुरोः तदुक्ताचरणं भक्त्या सर्वभावात्तदर्चनम् एतावदुक्त्वा विरते गुरौ द्विजो नत्वाब्रवीदद्य विचित्रमीक्षितं काशीपुरं वै भवता सहाखिलं यद्यत्समाख्यातमवेक्षितं समं क्वाहं क्व काशी क्व भवांस्तथापि वा अदृष्टपूर्वं सकलं प्रदर्शितं न त्वं नरो नासि सुरो न चेतरो नूनं परात्मैव परावरोऽस्यजः प्राग्ब्रह्मत्वमजोक्रियोऽपि बहुलं स्यामित्यभूद्धिस्तया सृष्ट्वैवाण्डभुवं ततो जगदिदं सृष्टं सधर्मं गुणैः स्वैस्वम्भो रमयन् विहंसि सदरीनत्रावतीर्यानिशं वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् कल्याकृष्टहृदुज्झितक्रतुनरत्रस्ताध्वराशीर्मुदे प्रातः सूर्य इवोदितोऽस्य जमहामोहान्धकारं ग्रसन् सद्धर्माश्रमसेतुमत्र शिथिलप्रायं सुदार्ढ्यं नयन् वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् सर्वानन्दनिधानरूपममलं सत्त्वं सुखं मूर्तिमत् प्रादुष्कृत्य जनत्रयान्तरमृगक्रीडावनं पावनं
संसारावटमग्नमुद्धरसि भो स्वीकृत्य तुर्याश्रमं वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् मूके गां दृशमन्धके सुतनयं वन्ध्यासु चासून्मृते सौभाग्यं विधवासु पल्लवमहो दत्तं सुशुष्केन्धने एवं भूत इयान्तवैषमहिमा त्रैलोक्यसंस्थाक्षमो वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् मुक्तावासमुमुक्षुकल्पविटपिन् भोकामिनां कामधुग्धारिद्र्यानलमेघदुष्कृतदवाग्ने तापितारामते श्रुत्यन्विष्टरजः पदं श्रुतविवादातीततत्त्वं महत् वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् भो योगीश्वर भावितं तव पदं तीर्थाश्रयं सज्जना जीवं कामिसुदैवतं च कमलालीलास्थलं निर्मलं विद्वद्वादकरण्डकं सुकृतसंस्थानं महत्पावनं वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् वेदागोचरते चरित्रममलं शक्तोऽत्र कः कृत्स्नशो वक्तुं वह्न्यबिनेन्दुभूखपवनात्मेतीह मूर्त्यष्टकम् एतद्विश्वमयं न चान्यदिह वा ओङ्काररूपेशितर्वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् कुण्डीदण्डकरं प्रशान्तममलं सन्न्यासिरूपं तव श्रीभीमामरजायुतिस्थितमजध्येयं शरण्यं मयि ज्ञातं तारकमीश सत्यमनिशं ब्रह्मन् स्थिरीकुर्वदो वन्दे श्रीनृहरे सरस्वतिवरं ते श्रीपदाब्जद्वयम् एवं स्तुवन्तं प्रभुराहतेऽर्पिता तुष्टेन भक्तिर्मयि खल्वहैतुकी भो पुत्रपौत्रादिसमस्तवंशजा भक्ता भविष्यन्ति ममैव निश्चितम् इतः परं म्लेच्छनिषेवणं जहि स्त्रिया सुतैश्चात्र सदैव तिष्ठ भोः द्विजोऽपि गत्वा गृहमानयत् स्त्रियं सुतांश्चतुष्टावजगद्गुरुं पुनः त्वं वाच्यवाचकतयेष जगन्मयो वा ओङ्कारवाच्य भगवन् त्रिगुणात्मकोऽसि आद्यन्तवर्जितपुराकृतभागधेयादृष्टं त्विदं तव परात्परसत्त्वरूपम् पापोऽपि पूतोऽस्मि तवाङ्घ्रिसंश्रयात् स्पर्शाश्रयाल्लोहमपीव काञ्चनं तप्तोऽपि शान्तोऽस्मि मुखेन्दुदर्शनाद्दीनोऽपि धन्योऽस्मि तव प्रसादतः स्तुत्वैवं श्रीगुरुं हृष्टः कारनाटकभाषया आवतारकथोद्घातं जगौ तस्य यथाक्रमं भगवान् तेन तुष्टः सन् दत्वेष्टं वरमाहतम् अयं ज्येष्ठसुतो मान्यो धन्यस्ते मेति वल्लभः इत्युक्त्वा नागनाथस्य मूर्ध्न्यधाच्छङ्करं करं तदैव गीष्पतिसमो वक्ता ज्ञाता बभूव सः सद्गुरुः प्राह विप्रन्ते भार्येयं सुभगा सती चतुरश्चतुरान् पुत्रान् लभेत् त्वमपि भाग्यभाक् इतः परं लेच्छलब्धवृत्तिं हित्वा कुटुम्बयुक् तिष्ठात्रैव तव श्रेयो भवेन्मे सुप्रसादतः
स्नात्वा स्वकैः सह तिथौ भाद्रशुद्धचतुर्दशे अनन्तव्रतमस्त्यद्य तारकं तत्त्वमाचर। धर्मः कृष्णोपदेशेन चरित्वा यद्व्रतं महत् दिव्यं सौख्यं सार्वभौमं भुक्त्वा गात् सतनुर्दिवम्। सायं देव उवाच भवान् देवोऽस्ति नोऽनन्तो भवत्सेवाव्रतं परं तथापि श्रोतुमिच्छामि को धर्मः कीदृशं व्रतम्। श्रीगुरुरुवाच धर्मो भूत्पाण्डवो राजास्तत्सदस्यां सुयोधनः मायाभ्रान्त्या पतन्मानि व्रीडितो जनहास्यतः जित्वा द्यूतमिषाद्धर्मं हृततच्छ्रीससानुजं वनाय प्रेरयत्सोऽपि तत्र गत्वा सुदुःखितः स एकदा गतं कृष्णं नत्वा शस्त्र्यनुजोऽब्रवीत् त्वन्नस्त्रातेति बिरुदं वहन्नोकं न वेत्सि किम्। श्रीकृष्ण उवाच बलवद्दैवमपि मां भजतां नेक्षते सदा त्वं मद्भक्तोऽपि मद्वाक्यात् कुर्वनन्तव्रतं महत् कोऽनन्तस्तद्व्रतं कीदृक् पुरा केन कृतं वद इति धर्मानुयोगं सश्रुत्वा वक्तुं प्रचक्रमे। चराचर जगत्कालभूताद्यात्माप्यहं विभुः कर्म प्रयोजनगुणैर्भूपानन्तोऽस्म्यहं पृथक्। भाद्रशुक्लचतुर्दश्यामनन्तव्रतमुत्तमं व्रतिनोऽनन्तफलदं तत्कुर्विष्टमवाप्स्यसि। ऋषिः सुमन्तुः प्रागासीद्वासिष्ठो गौतमीपतिः तत्स्त्रीः कन्यां प्रसूयैकां मृतान्योद्वाहिता मुना सा दुःशीला कलिद्वेषप्रिया चण्डीपतिं सुतां क्रूरा तौ त्रासयामास कन्यापि ववृधे शुभा चित्रक्रियापटुं सोदात् सच्छीलगुणलक्षणां कौण्डिन्याय स्वगृह्योक्तब्राह्मोद्वाहविधानतः तत्र श्वशुरवात्सल्यात् स्थित्वा मासद्वयं मुनिः श्वश्रूत्रस्तो ययौ वध्वा कौण्डिन्यश्वशुराज्ञया चण्ड्याररं दृढं बद्ध्वा पाथेयं नार्पितं स तु प्रादाद्बहिस्थगोधूमपुलाकं तौ ततो गतौ मध्याह्ने तस्थतुर्नद्यां चिरन्तीः प्रेक्ष्य तत्र सा गत्वार्चयन्तीः प्राहेदं युष्माभिः क्रियते किमु। स्त्रिय ऊचुः भाद्रशुद्धचतुर्दश्यामद्यानन्तव्रतं शृणु स्नात्वा रक्ताम्बरं धृत्वा रक्तसूत्रे चतुर्दश ग्रन्थीन् बद्ध्वा सप्तफणदर्भशेषे निधायतं कुम्भोपरि चतुर्बाहुं ध्यात्वानन्तं प्रपूज्य च दत्त्वा चतुर्दशापूपान् ब्रह्मणे जीर्णदोरकं विसृज्य दत्त्वा नूत्नं स्वे बद्ध्वा हस्ते च दम्पती सन्तर्प्याब्दे घटान् दद्याच्चतुर्दश चतुर्दशे प्रत्यब्दं पूजयेद्भक्त्या वरं नातः परं व्रतं कुर्वदोभीष्टदमिति प्रोक्त्वा स्यैदोरकं ददुः सापि तत्र व्रतं कृत्वा पतिं प्राप सदोरका ततो यान्तौ धनी कश्चिद् ग्रामं नीत्वा श्रियं ददौ तत्रानन्तप्रसादात्तौ श्रीमानाढ्यौ बभूवतुः
दोरं दृष्ट्वैकदाग्नौ स जहौ मत्वा वशीकृतिं श्रीदानन्तं न त्यजेति वारितोऽपि तया ऋषिः तदा हृताग्न्यरिभ्यः श्रीस्ततोऽनन्तं स्मरन्नटन् वनेऽनन्तः क्वेति सगो दृगाः पृष्ट्वापकश्मलं तस्मै नीत्वा वृद्धविप्ररूपेण पुरमद्भुतं स्वं रूपं दर्शयामास तुष्टावानन्तमप्यसौ जय सर्वेश्वरानन्त विश्वव्यापिञ्जनार्दन त्वन्मायामोहितधिया कृतान् मन्तून् क्षमस्व मे। श्रीमदनन्त उवाच न दैन्यं दुष्कृतं तेऽत्र श्रियं भुक्त्वा पुनर्वसुः नक्षत्रेषु प्रसादान्मे भविष्यसि महामुने। ऋषिरुवाच केऽपि सत्फलिताम्रस्य फलं नाश्नन्ति गोर्मुखे तृणं नैति पशोश्चापि स्वाद्वपूर्णे सरोवरे जीवास्पृष्टे ग्रतो दीनौ खरे भौ च द्विजोजरन् एते दृष्टा मयैतेषां कुतो भूदीदृशी स्थितिः। श्रीमदनन्त उवाच शिष्यान्नापाठयन्मत्तो विद्वांस्तेनाम्र ईदृशः गौर्जाता मोघभूदानाद्वृषो दाता भवद्धनी अन्योन्यदानग्रहणादीदृश्यौस्तः सरस्युभे खरः क्रोधी भोमदी च द्विजोऽहं तेऽपि मोचिताः इति लब्धवरोऽनन्तं न त्वैत्यस तथाभवत् तस्माद्व्रतोत्तमं धर्मव्रतं च रहितं भवेत् इति कृष्णो ब्रवीत्सोऽपि व्रतं कृत्वा हताहितः अकण्टकं चिरं राज्यमृद्धं भुक्त्वामृतं ययौ त्वमप्याचर विप्रेदमत्रामुत्रापि सौख्यदम् इत्युक्तः प्रभुणानन्तव्रतं चक्रे द्विजोत्तमः तत्र स्थित्वा स्वकैः सार्धं प्रेत्य सायुज्यमाप्तवान् तद्वंशजा अपि गुरोः प्रसादात् तादृशोऽभवन् त्वमपि दृक्तत्प्रसादाद् भक्तिमानसि सद्गुरौ माभीस्तरिष्यसि भवं मृगतृष्णोपमं द्रुतम्। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते भक्तियोगे सायं देवभक्तिवर्णनं नाम 20तमः अवधूतचिन्तन श्रीगुरुदेवदत्त।